वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवतां समेषां हार्दं स्वागतं व्याहरामि। अहं बी.वी. वेङ्कटरमणः कर्नाटकसंस्कृतविश्वविद्यालये सहाचार्यपदे कार्यं कुर्वाणः भवतां पुरतः लघुमञ्जूषा ग्रन्थे शक्तिप्रकरणं पाठन अन्तर्गततया आर्यम्लेच्छाधिकरणनिरूपणम् इति शीर्षकमेकं पाठं भवतां पुरतः उपस्थापयितुम् इहागतोऽस्मि। प्रिय छात्राः, शक्तिस्वरूपप्रतिपादन अनन्तरं तद्ग्राहकस्य तादात्म्यस्य विवरणं कृतं। तदनु प्रसङ्गसङ्गत्या शब्दप्रामाण्यम् अस्ति उत नेति विचारः कृतः। तत्समाप्य शक्तेराश्रयः कः इत्याकाङ्क्षायां विगते पाठे अपभ्रंशे शक्तिरस्ति न वेति विस्तरेण चर्चा कृता। तत्र स्वमतं किमिति उपस्थाप्य महता प्रयासेन अपभ्रंशेषु शक्तिर्नास्तीति वदतां नैयायिकानां मतम् अनूद्य दूषितम्। एवञ्च शक्तेराश्रयाः न केवलं साधुशब्दाः असाधुशब्दा अपि भवन्ति इति विगते पाठे प्रपञ्चितम्। किन्तु तत्र यत् प्रपञ्चितं तत् तावत्पर्यन्तं न सुदृढं भवति यावत्पर्यन्तं बाधकानि न परिह्रियन्ते। अतः अपभ्रंशेषु शक्तिरस्तीति वचनस्य विरुद्धार्थप्रतिपादकमेकमधिकरणं मीमांसादर्शने प्रसिद्धम् आर्यम्लेच्छाधिकरणमिति। एवञ्च विरुद्धार्थप्रतिपादके अधिकरणे ऋषिप्रणीते जागर्ति सति कथमस्मदुक्तं सुदृढं स्यात्। अतः प्रथमतः सः विरोधः परिहरणीयः। तदर्थं तस्य अधिकरणस्य वास्तविकाशयः प्रकटनीय इति पाठोऽयम् आरब्धः। पूर्वस्य पाठस्य इदानीं पाठ्यमानस्य च का सङ्गतिः इति इदानीम् उक्तप्रायमेव। शीर्षकं दृष्ट्वा तु बालोऽपि अवगच्छति यत् पाठस्यास्य किमस्य उद्देश्यमिति। आर्यम्लेच्छाधिकरणार्थनिरूपणमेव अस्य पाठस्य मुख्यम् उद्देश्यम्। तदन्तर्गततया अधिकरणस्वरूपं किं वर्तते इति निरूपणम्, आर्यानार्यभेदप्रदर्शनं, शिष्टानां लक्षणं, के नाम शिष्टाः इति प्रतिपादनम्, उक्तार्थे जैमिनिमहर्षेः सूत्रसंवादः, शबरस्वामिनां व्याख्यायाः वार्तिककारस्य व्याख्यायाश्च विरोधोद्भावनं, न्यायभाष्यकाराणामपि सम्मतिप्रदर्शनम् इत्येवं रीत्या अनेके अंशाः अत्र बोध्यन्ते। ते सर्वेपि पाठस्यास्य उद्देश्यानि इति परिगणनीयानि। सर्वेपि एकमेव विषयमवलम्ब्य प्रवर्तन्ते यत् अपभ्रंशे शक्तिरस्ति न वेति विचारः। तमेव विचारमाश्रित्य प्रवर्तन्ते। अतः पूर्वस्य पाठस्य एव पूरकः पाठोऽयमिति कथने बाधकं किमपि नास्ति। छात्राः, इदानीं यदुक्तम् अस्य पाठस्य मुख्यमुद्देश्यम् आर्यम्लेच्छाधिकरणार्थनिरूपणमिति, तदिदानीं किमिति पश्यामः। अस्ति मीमांसादर्शने आर्यम्लेच्छाधिकरणमिति एकं प्रसिद्धमधिकरणम्। आर्यम्लेच्छौ अधिकृत्य प्रवृत्तमधिकरणमिति आर्यम्लेच्छाधिकरणम् इति व्यवहारः। अधिकरणं नाम विषय संशय पूर्वपक्ष सिद्धांत प्रतिपादकः वेदवाक्यविशेषः अधिकरणम् इत्युच्यते। वेदवाक्यार्थनिर्णायको वाक्यविशेषः अधिकरणमित्युच्यते। तत्र हि अधिकरणे म्लेच्छ शब्देन अपशब्दवक्तारो ग्राह्याः
कथं ज्ञातमेतत् तस्मान्न म्लेच्छित वै नापभाषित वै इति महाभाष्येन तथैव लभ्यते। तत्र च अधिकरणे अपभ्रंशानां शक्तिर्नास्ति इति निरूपितमस्ति। एवं सति कथमस्माभिः अपभ्रंशेषु शक्तिरस्ति इति प्रतिज्ञातुं शक्यते? यथा कथञ्चित् विगते पाठे प्रतिज्ञातं चेदपि कथं वा तद्रक्षितं भवति? अतः अस्माभिः अधिकरणस्य वास्तविकोऽर्थो ज्ञातव्यः। सर्वप्रथमं कुतः तदधिकरणं विरुद्धमर्थं प्रतिपादयति इति ज्ञातव्यम्। तदनु तत्परिहाराय कथं तदधिकरणं व्याख्यातुं शक्यते इति चिन्तनीयम्। श्रूयतां जागरूकतया, शास्त्रान्तरसम्बद्धविषयः इति कृत्वा जागरूकतया श्रोतव्यं। यवमयश्चरुर्भवति इति वेदवाक्यं वर्तते। तदर्थनिर्णयाय इदमधिकरणं प्रवृत्तम्। आर्याः यवशब्दं दीर्घशूके प्रयुञ्जते तमेव बुध्यन्ते च। म्लेच्छास्तु यवशब्दं कङ्गौ प्रयुञ्जते तमेव बुध्यन्ते च। तत्र किं ग्राह्यमिति विचारे आर्यप्रसिद्धार्थ एव ग्राह्यः। यतो हि म्लेच्छाः अपशब्दवक्तार इति इदानीमेव महाभाष्यवचनमुल्लिख्य प्रतिपादितम्। एवञ्च म्लेच्छानाम् अपशब्दवक्तॄणां ये शब्दाः ते अपशब्दा एवेति तेषां शक्तिरेव नास्ति। अतः तैः प्रयुज्यमानस्य शब्दस्य अनार्यप्रसिद्धार्थनिरूपितशक्तिरेव नास्ति। आर्यैः प्रयुज्यमान एव शब्दः साधुरिति स एव शक्त इति तस्यैवात्र परिग्रहणं कर्तव्यमिति सिद्धान्तितम्। एवञ्च अस्मादधिकरणात् स्पष्टमेव ज्ञायते यत् अपभ्रंशस्य शक्तिर्नास्तीति। एवं सति कथं वैयाकरणैः अपभ्रंशे शक्तिः साधयितुं शक्यते इति मुख्यः प्रश्नः। अत्रोच्यते न तेन अधिकरणेन अपभ्रंशे शक्तिर्नास्ति इति प्रतिपाद्यते। न वा अपभ्रंशे शक्त्यभावात् असाधुत्वाच्च न तैः प्रयुक्तः शब्दो ग्राह्य इत्युच्यते। अपितु वैदिकशब्दार्थसन्देहे सति यं शब्दं यत्रार्थे आर्याः प्रयुञ्जते तेन शब्देन तदर्थ एव ग्राह्य इति निर्णयः क्रियते। वेदार्थनिर्णये तेषामेव अधिकारेण आर्यप्रसिद्धेरेव बलवत्वात् आर्याणामेव वैदिककर्मण्यधिकारात् तेषामेव प्रसिद्धेः बलवत्वमित्यर्थः। एवञ्च अनेन अधिकरणेन वेदार्थसंशये सति आर्यप्रसिद्धोऽर्थो ग्राह्यः इत्युक्तत्वात् याज्ञे कर्मणि अनार्यैरपि दीर्घशूके अर्थविशेषे एव यवशब्दः प्रयोक्तव्यः। अन्यत्र तावत् स्वस्वव्यवहारेव निर्णायको भवतीति आर्यैः दीर्घशूको ग्राह्यः अनार्यैः प्रियङ्गो ग्राह्य इति सिद्धान्तः। एवञ्च अनेन अधिकरणेन अपशब्दानाम् अशक्तत्वं नैव प्रतिपाद्यते, अपितु वेदार्थनिर्णये तेषामेव प्रसिद्धिः प्रबला इति मात्रं बोध्यते इति न अपभ्रंशानां शक्तिमङ्गीकुर्वतां वैयाकरणानां मतस्य विरोधः। एतावता ग्रन्थेन वेदार्थसंशये सति आर्यप्रसिद्धार्थ एव ग्राह्यः न तु अनार्यप्रसिद्धार्थ इति आर्यं म्लेच्छाधिकरणेन निरूप्यते इति ज्ञातम्। किन्तु आर्याणामेव प्रसिद्धेः बलवत्वं कुतः? के नाम आर्याः अनार्यानाम के इति अज्ञात्वा आर्यप्रसिद्धेः बलवत्वं प्रतिपाद्यापि किं प्रयोजनं स्यात्? अतः प्रथमम् आर्यानाम के इति ज्ञातव्यम्। आर्यानाम शिष्टाः, आर्याणां शिष्टत्वादेव तेषां प्रसिद्धेः बलवत्वमिति अधिकरणस्य आशयः। एतावतापि छात्राः मुक्तसंशया न भवन्तीत्यहं जानामि। यतो हि
आर्याणामेव प्रसिद्धेः बलवत्वं कुत इति प्रश्नस्य आर्याणां शिष्टत्वादेव तेषां प्रसिद्धेः बलवत्वम् इति समाधाने सति शिष्टत्वं नाम किं, के नाम शिष्टाः इति प्रश्नस्तु पुनः जागर्त्येव। अतः शिष्टत्वं नाम किमिति परिष्कृते सति आर्यम्लेच्छाधिकरणे किमर्थम् आर्याणां प्रसिद्धेः बलवत्वं प्रदर्शितम् इति स्पष्टं भवति। तथा च महाभाष्यमस्ति के पुनः शिष्टाः वैयाकरणाः कुत एतत् शास्त्रपूर्विका हि शिष्टिः वैयाकरणाश्च शास्त्रज्ञाः यदि शास्त्रपूर्विका शिष्टिः शिष्टिपूर्वकञ्च शास्त्रं तदितरेतराश्रयं भवति इतरेतराश्रयाणि न प्रकल्पन्ते एवं तर्हि निवासतश्च आचारतश्च स च आचार आर्यावर्ते एव कः पुनरार्यावर्तः प्रागादर्शात् प्रत्यक्कालकवनात् इति दक्षिणेन हिमवन्तम् उत्तरेण पारियात्रम् ये तस्मिन् आर्यावर्ते निवासिनो ये ब्राह्मणाः कुम्भीधान्याः अलोलुपाः अगृह्यमानकारणाः किञ्चिदन्तरेण कस्याश्चिद् विद्यायाः पारगताः तत्र भवन्तः शिष्टाः इति। एवञ्च अस्माद् भाष्यवचनात् स्पष्टमेव प्रतिपादितं के नाम शिष्टा इति। अत्र च भाष्ये आचारतश्च इति कथनात् न केवलम् आर्यावर्ते निवासमात्रेण शिष्टो भवति अपि तु उक्त आचार विशिष्टोऽपि स्यात् तादृश एव शिष्ट इति कथ्यते। तेषाम् एतादृश सदाचार संपन्नत्वादेव तेषां शिष्टानाम् अर्थात् आर्याणां प्रसिद्धेरेव बलवत्वम् इति तदाशयः। उक्तञ्च वाक्यपदीये हरिणापि शब्दतत्त्वविदशिष्टाः शब्दार्थेषु व्यवस्थिता इति। शब्दतत्त्वं नाम शब्दार्थयोः तादात्म्यं। शिष्टाः पूर्वोक्तगुणसम्पन्नाः अतीन्द्रियार्थद्रष्टारः। ते हि इन्द्रियव्यापारं विनापि योगबलात् शब्दार्थयोः तादात्म्यं द्रष्टुं शक्नुवन्ति। अतः ते एव शब्दार्थेषु व्यवस्थिताः अर्थात् शब्दार्थविषये संशये सति ते एव प्रमाणत्वेन व्यवस्थिताः इति आर्यम्लेच्छाधिकरणस्य सारः। अयं सारः अनया कारिकया संक्षेपेण हरिणापि प्रतिपादितः। अत्र च कारिकायां शिष्टानां प्रसिद्धेः बलवत्वं बोध्यते, आर्यम्लेच्छाधिकरणेन च आर्याणां प्रसिद्धेः बलवत्वं बोध्यते। एवं सति कथमेषा कारिका तदधिकरणसारबोधिका इति तु न प्रष्टव्यम्। यतोहि पूर्वमेव मया उक्तं यत् आर्यानाम शिष्टाः इति। अतो मीमांसाधिकरणे आर्यप्रसिद्धिरित्यस्य शिष्टप्रसिद्धिरित्येव अर्थः। अतो न कारिकायाः मीमांसाग्रन्थस्य च विरोधः। एतावता ग्रन्थेन आर्यम्लेच्छाधिकरणं स्वकीयैः शब्दैः निरूपितं नागेशेन, किन्तु तदुक्तार्थे प्रामाण्यसंशयो मा भूदिति मीमांसासूत्रभाष्यवार्तिककाराणां संवादेन स्वोक्तं दृढयितुमिच्छति नागेशः। तथा च जैमिनिसूत्रं तेष्वदर्शनात् समाविप्रतिपत्तिः स्यादिति। तेष्वदर्शनात् समाविप्रतिपत्तिः स्यात् यवमयश्चरुर्भवति वराही उपानहौ वैतसे कटे प्राजापत्यान् संचिनोति इति वेदवाक्ये व्यवहार इति वेदवाक्ये यव वराह वेतश शब्दान् समामनन्ति। तत्र केचित् यवशब्दं दीर्घशूके प्रयुञ्जते, केचित् प्रियङ्कुषु। वराह शब्दं केचित् शूकरे, केचित् कृष्णशकुनौ। वेतस शब्दं
केचित् मंजुलके केचित् जम्वा तेषु अदर्शनात् तेषु विरोधस्य अदर्शनात् उभयथा पदार्थबोधकत्वात् समाविप्रतिपत्तिः तुल्यज्ञानम् इति सूत्रस्य अर्थः। शब्दार्थस्य लोकप्रमाणत्वेन विरोधाभावात् समाविप्रतिपत्तिः विकल्पः स्यादिति तेष्वदर्शनात् समाविप्रतिपत्तिः स्यात् इति मीमांसा सूत्रस्य अर्थः इति पूर्वपक्षसूत्रस्य अर्थः। एवञ्च यवशब्दात् दीर्घशूकस्य ग्रहणम् उत प्रियङ्गोः ग्रहणं कर्तव्यमिति संदेहः सम्पन्नः इति आर्यम्लेच्छाधिकरणस्य पूर्वपक्षप्रतिपादकं सूत्रमिदं। ततः स्वयं जैमिनि महर्षिणीव सिद्धान्तितं यत् शास्त्रस्थानां तन्निमित्तत्वात् इति। यवशब्दो यदि दीर्घशूके प्रसिद्धः तर्हि सादृश्यात् प्रियङ्गुषु भवति। यदि प्रियङ्गौ प्रसिद्धः तदा सादृश्यात् दीर्घशूके भवति। किं सादृश्यं? पूर्वसस्ये क्षीणे भवन्ति दीर्घशूकाः प्रियङ्गवश्च एतत्तयोः सादृश्यम् कः पुनरत्र निश्चयः इति वार्तिककृता आशङ्क्य यः शास्त्रस्थानां स शब्दार्थः इति सिद्धान्तसूत्रस्य अर्थविवरणं कृतम्। पुनस्तत्रैवाशङ्का कृता के पुनः शास्त्रस्थाः इति। शिष्टा एव शास्त्रस्थाः तेषाम् अविच्छिन्ना स्मृतिः शब्देषु वेदेषु च तेन शिष्टा एव निमित्तं श्रुतिस्मृत्यर्थावधारणे इति सिद्धान्तसूत्रस्य सारः प्रतिपादितः। ततश्च आर्यम्लेच्छाधिकरणस्य अयं सिद्धान्तो भवति यत् यत्र अन्यावोषधयो म्लायन्ते अथैते मोदमानास्तिष्ठन्ति इति दीर्घशूकानेव दर्शयति वेदः। वेदे दर्शनात् अविच्छिन्नपारम्पर्यो दीर्घशूकेषु यवशब्दः प्रयुज्यते तस्मात् प्रियङ्गुषु गौणः। एवञ्च अस्मात् अधिकरणात् स्पष्टमेव लभ्यते यत् अपभ्रंशे शक्तिविरहात् न म्लेच्छप्रसिद्धार्थस्य अग्रहणम् अपितु आर्यप्रसिद्धेः बलवत्वादार्यप्रसिद्धार्थस्यैव ग्रहणमिति। अस्मात् अधिकरणात् स्पष्टमेव लभ्यते यत् अपभ्रंशे शक्तिविरहात् न म्लेच्छप्रसिद्धार्थस्य अग्रहणम् अपितु आर्यप्रसिद्धेः बलवत्वात् आर्यप्रसिद्धार्थस्यैव ग्रहणमिति। अतः वैयाकरणानां सिद्धान्तस्य न कापि क्षतिरस्ति। एतावता मीमांसा सूत्रमुपादाय यदधिकरणस्वरूपं प्रदर्शितं तच्च वैयाकरणमतानुकूलम् इत्यत्र नास्ति संशयः। किन्तु तत्रैव अधिकरणे अधिकरणस्वरूपव्याख्या सन्दर्भे भाष्यवार्तिकयोः कश्चन विरोधो दृश्यते। यद्यपि तदस्माकं वस्तुतः अप्रकृत एव विषयः तथापि ग्रन्थे नागेशेन अनूदितः तस्मात् बोधनीय इति विषयोऽत्र उपस्थाप्यते। तथा हि अधिकरणसिद्धान्तः यो वर्तते यवमयश्चरुर्भवतीत्यत्र यवशब्दः दीर्घशूकार्थकः आर्यप्रसिद्धो ग्राह्यः इति तत्र उभयोः न कापि विप्रतिपत्तिः। किन्तु आर्यप्रसिद्धार्थः दीर्घशूक एव ग्राह्यः इति निर्णयः कथं जात इति प्रश्ने तत्र विमतौ भाष्यवार्तिककारो। भाष्यकारस्तु कथयति यत् यत्रान्यावोषधयो म्लायन्ते अथैते मोदमानास्तिष्ठन्ति इति वाक्यशेषात् यवशब्दस्य दीर्घशूके एव शक्तिः आर्याणामिति भाष्यकर्तुर्व्याख्या। किन्तु नेयं व्याख्या वार्तिककृता स्वीक्रियते। वार्तिककर्तुस्तु अयमभिप्रायः यत्र आर्याणामेव संशयः तत्रैव वाक्यशेषेण निर्णयः। प्रकृते तु
न द्वयोः आर्यप्रसिद्धयोः अर्थयोः संशयः अपितु आर्यप्रसिद्धार्थस्य म्लेच्छप्रसिद्धार्थस्य च संशयः। तादृशस्थले न वाक्यशेषस्य प्रसंगः। अन्यथा आर्यप्रसिद्धेः बलवत्वादेव सिद्धे वाक्यशेषवैयर्थ्यप्रसंगः स्यात्। अपि च अधिकरणस्य आरम्भे कुतः विप्रतिपत्तिरिति निरूपणावसरे भाष्यकृता तु यवशब्दः दीर्घशूकेषु शक्तः सादृश्यात् प्रियङ्गुषु वर्तते इति प्रतिपादितम्। तदपि नाङ्गीक्रियते वार्तिककृता। यतोहि यदि एकत्रार्थे शक्तः अपरत्र तु केवलं सादृश्यात् प्रयुज्यते तर्हि यत्र शक्तिः स एवार्थः बलवान् इति कस्य ग्रहणमिति संशयश्चैव अप्रसंगे उभयोरपि ग्रहणप्रसंग इति विकल्पश्चैव अभावेन अधिकरणरचनासंगतिरेव स्यात्। सूत्रकृत समाविप्रतिपत्तिः इति दुक्तं तदेव संगतं च स्यात्। अतः सूत्रे तेषु अदर्शनात् इत्यस्य उभयपदार्थबोधकत्वात् शब्दस्य विरोधादर्शनात् इत्येव व्याख्या स्वीकर्तव्या। तदैव उभयत्रापि शक्ते सत्वात् उभयोः ग्रहणप्रसंगे किं ग्राह्यमिति विचारयितुम् अधिकरणरचना संगच्छते च। अन्यथा आर्यम्लेच्छाधिकरणस्यैव अनुत्थितिः स्यात्। इति संक्षेपेण भाष्यवार्तिकयोः विरोधम् उद्भाव्य वार्तिककाराणां मतं समर्थ्य नागेशः स्वोक्तार्थे न्यायभाष्यकर्तुः संवादमपि प्रदर्शयितुमिच्छति। अद्यतनपाठस्य आरम्भे एव प्रतिज्ञातं यत् अपभ्रंशे शक्तिसाधनम् इति शीर्षकः यो विगतः पाठः अस्ति तस्यैवायं पूरकः इति। अतः अपभ्रंशे शक्तिसाधनाय प्रतिबन्धकमिव भातं यदधिकरणम् आर्यम्लेच्छाधिकरणं तस्य विरोधपरिहारः कृतः। विरोधे परिहृते सति अपभ्रंशे शक्तिः सिद्धा भवति। एवम् अपभ्रंशे शक्तौ सिद्धायां पुनस्तत्र न्यायभाष्यकृतां संवादमपि प्रदर्शयति नागेशः। एवं न्यायभाष्यकृतां संवादप्रदर्शनेन अपभ्रंशे शक्तिर्नास्तीति नैयायिकस्य भ्रमोऽपि अपास्तो भवति। अतः अयं संवादः विगतपाठस्य प्रसङ्गः इति न भ्रमितव्यं। यतोहि पूर्णस्य पाठस्य विगतप्रसङ्गे सत्वात्। तथा चोक्तं न्यायभाष्यकृता आप्तोपदेशशब्द इति। प्रमाणभूतस्य शब्दस्य किं लक्षणम् इति प्रश्ने न्यायभाष्यकृता समाहितम् आप्तोपदेशशब्दः इति। तत्र प्रसंगे को नाम आप्तः इति प्रश्नं कृत्वा अर्थसाक्षात्कारवान् आप्तः सः यथा दृष्टार्थबुबोध इषया यं प्रयुङ्क्ते स प्रमाणशब्दः इति ऋष्यार्यम्लेच्छानां समानम् आप्तलक्षणम् आह न्यायभाष्यकारः। एवञ्च यथा दृष्टं तथैव यो बोधयितुमिच्छति स आप्तः तस्य शब्दः प्रमाणम् इति कथनावसरे यः संस्कृतभाषया बोधयितुमिच्छति सः आप्तः इति भाष्यकृतानोक्तं। तस्मात् अपभ्रंशानामपि बोधकत्वं भाष्यकृता स्वीकृतमेव। अन्यथा अपभ्रंशानां शक्तेरेव अभावे कथं लेच्छानां यथार्थबोधकत्वरूपम् आप्तत्वं प्रतिपादितं संगतं स्यात्। अतएव वेद आर्यम्लेच्छानां समानमाप्तलक्षणम् इत्यपि अन्ते निगदितं भाष्यकृता। अत्र च विषये न केवलं न्यायभाष्यकाराणां संवादः अपितु सूत्रकाराणामपि संवादो दृश्यते। तथा च सूत्रमस्ति सामयिकशब्दादर्थसम्प्रत्ययः इति। तत्र च सूत्रे शब्दाज्जायमानः प्रत्ययः
ಸಂಕೇತಾಧೀನ ವಾಚ್ಯವಾಚಕ ಭಾವಾಪರ ಪರ್ಯಾಯ ಶಕ್ತ್ಯಾಖ್ಯ ಸಂಬಂಧ ವಿಶೇಷಕೃತಃ ಇತಿ ಪ್ರತಿಪಾದ್ಯತೆ. ಪುನಃ ಶ್ರೂಯತಾಂ. ತತ್ರ ಚ ಸೂತ್ರೇ ಶಬ್ದಾತ್ ಜಾಯಮಾನಃ ಪ್ರತ್ಯಯಃ ಸಂಕೇತಾಧೀನ ವಾಚ್ಯವಾಚಕ ಭಾವಾಪರ ಪರ್ಯಾಯ ಶಕ್ತ್ಯಾಖ್ಯ ಸಂಬಂಧ ವಿಶೇಷಕೃತಃ ಇತಿ ಪ್ರತಿಪಾದ್ಯತೆ. ತತ್ರ ಕೇವಲಂ ಸಾಧುಶಬ್ದಜನ್ಯ ಪ್ರತ್ಯಯ ಏವ ಸಂಕೇತಾಧೀನ ಶಕ್ತಿಕೃತಃ ಇತಿ ನೋಕ್ತಂ. ಅಪಿತು ಸಾಧ್ವಸಾಧು ಉಭಯಸಾಧಾರಣ ಶಬ್ದಶಬ್ದಂ ಪ್ರಯುಜ್ಯ ಶಬ್ದಮಾತ್ರಜನ್ಯ ಪ್ರತ್ಯಯ ಸಂಕೇತಾಧೀನ ಶಕ್ತಿಕೃತಃ ಇತ್ಯುಕ್ತಮಸ್ತಿ. ಏತಚ್ಚ ಕಥನಂ ಅಪಭ್ರಂಶೆ ಶಕ್ತಿಂ ವಿನಾ ನೈವ ಸಂಗಚ್ಛತೆ ಇತಿ ತತ್ರಾಪಿ ಶಕ್ತಿ ಸಿದ್ಧ್ಯತಿ. ಅಸ್ತು ನ್ಯಾಯಸೂತ್ರಭಾಷ್ಯಕೃತಾಂ ಸಂವಾದೇನ ಅಪಭ್ರಂಶೆ ಶಕ್ತಿ ಕಿಂತು ತೇಷಾಂ ಸಾಧುತ್ವಾಪಪ್ತಿರಪರಿಹಾರ್ಯಾ ಸ್ಯಾತ್. ಯತೋಹಿ ಶಕ್ತಃ ಸಾಧುರಿತಿ ಸಿದ್ಧಾಂತಾತ್ ಅಪಭ್ರಂಶೇಪಿ ಶಕ್ತಿಸ್ವೀಕಾರೆ ತೇಷಾಮಪಿ ಸಾಧುತ್ವಂ ಸ್ಯಾದಿತಿ ಚೇತ್ ಉಚ್ಯತೆ ನ ಅಸ್ಮಾಕಂ ಮತೆ ಶಕ್ತತ್ವಮೇವ ಸಾಧುತ್ವಮಿತಿ ಸ್ವೀಕ್ರಿಯತೆ. ಅಪಿತು ವ್ಯಾಕರಣ ವ್ಯಂಗ್ಯ ಅರ್ಥ ವಿಶಿಷ್ಟ ಶಬ್ದನಿಷ್ಠ ಪುಣ್ಯಜನಕತಾವಚ್ಛೇದಕೋ ಜಾತಿ ವಿಶೇಷ ಸಾಧುತ್ವಂ ಇತಿ ಸ್ವೀಕ್ರಿಯತೆ. ಏವಂಚ ಅಪಭ್ರಂಶೆ ಶಕ್ತಿ ಸ್ವೀಕಾರೇಪಿ ತೇಷು ವ್ಯಾಕರಣ ಸಂಸ್ಕಾರ್ಯತ್ವಾಭಾವಾತ್ ವ್ಯಾಕರಣ ವ್ಯಂಗ್ಯ ಜಾತಿ ವಿಶೇಷೋ ನಾಸ್ತಿ ಇತಿ ಸಾಧುತ್ವಂ ವಾರಯಿತುಂ ಶಕ್ಯತೆ. ಅತೋ ನ ವೈಯಾಕರಣಮತೆ ಕೋಪಿ ದೋಷಃ. ಪ್ರಿಯ ಛಾತ್ರಾಃ, ಏತಾವತಾ ಅಪಭ್ರಂಶೇಷು ಶಕ್ತಿಃ ಇತಿ ವೈಯಾಕರಣೈಃ ಸಾಧಯಿತುಂ ಪ್ರಯಾಸೆ ಕ್ರಿಯಮಾಣೆ ತತ್ರ ಬಾಧಕತ್ವೇನ ಉದ್ಭೂತಂ ಯದಧಿಕರಣಂ ಆರ್ಯಮ್ಲೇಚ್ಛಾಧಿಕರಣಮಿತಿ ತಸ್ಯ ವಿರೋಧ ಪರಿಹಾರಃ ಕೃತಃ. ಸಿಂಹಾವಲೋಕನನ್ಯಾಯೇನ ಪ್ರಕೃತಪಾಠಸ್ಯ ಸಾರಮವಲೋಕಯಾಮಃ. ಪ್ರಕೃತಪಾಠೋಯಂ ವಿಗತಸ್ಯೈವ ಪಾಠಸ್ಯ ಪೂರಕಃ. ಅತಃ ಅಯಮಪಿ ಪಾಠಃ ಅಪಭ್ರಂಶೆ ಶಕ್ತಿಸಾಧಕಃ. ವಿಗತೆ ಪಾಠೆ ಬಹುಭಿಃ ಯುಕ್ತಿಭಿಃ ಅಪಭ್ರಂಶೆ ಶಕ್ತೌ ಸಾಧಿತಾಯಾಂ ಸತ್ಯಾಂ ಮೀಮಾಂಸಾಧಿಕರಣೇನ ಸಹ ವಿರೋಧೋ ಜಾತಃ. ಅತಃ ತಂ ವಿರೋಧಂ ಪರಿಹರ್ತುಂ ಪಾಠೇಸ್ಮಿನ್ ಆರ್ಯಮ್ಲೇಚ್ಛಾಧಿಕರಣಸ್ಯ ವಾಸ್ತವಿಕಃ ಅರ್ಥಃ ಕಃ ಕಥಂ ತೇನ ಅಧಿಕರಣೇನ ಸಹ ವಿರೋಧೋ ನಾಸ್ಮಾಕಂ ಭವತಿ ಇತ್ಯಾದಿಕಂ ಪ್ರತಿಪಾದಿತಂ. ತಸ್ಮಿಂಶ್ಚ ಅಧಿಕರಣೆ ಯವಶಬ್ದಸ್ಯ ದೀರ್ಘಶೂಕೆ ಏವ ಶಕ್ತಿರಿತಿ ಸಿದ್ಧಾಂತಿತಂ. ತತ್ರ ಚ ಕಾರಣಂ ನ ಅಪಭ್ರಂಶಾನಾಂ ಶಕ್ತಿವಿರಹಃ ಅಪಿತು ವೇದಾರ್ಥನಿರ್ಣಯೇ ಕರ್ತವ್ಯೇ ವಿಕಲ್ಪೇ ಪ್ರಸಕ್ತೆ ಸತಿ ತತ್ರ ಆರ್ಯಾಣಾಮೇವ ಅಧಿಕಾರಾತ್ ಆರ್ಯಪ್ರಸಿದ್ಧೇರೇವ ಬಲವತ್ವಾತ್ ಆರ್ಯಪ್ರಸಿದ್ಧಾರ್ಥ ಏವ ಗ್ರಾಹ್ಯ ಇತಿ ಸಿದ್ಧಾಂತಿತಂ. ಏವಂಚ ತೇನ ಅಧಿಕರಣೇನ ನ ಅಪಭ್ರಂಶೆ ಶಕ್ತಿ ನಿರಾಕ್ರಿಯತೆ. ಅಯಮೇವಾಂಶಃ ಹರಿಕಾರಿಕಯಾಪಿ ಪ್ರತಿಪಾದಿತಃ. ಕಿಂತು ತತ್ರ ಕಾರಿಕಾಯಾಂ ಆರ್ಯ ಇತಿ ಶಬ್ದಸ್ಯ ಸ್ಥಾನೆ ಶಿಷ್ಟ ಇತಿ ಶಬ್ದಃ ಪ್ರಯುಕ್ತಃ. ತಸ್ಮಾತ್ ಮೀಮಾಂಸಾಧಿಕರಣೆ ಆರ್ಯಪ್ರಸಿದ್ಧೇಃ ಪ್ರಾಬಲ್ಯಂ ಪ್ರತಿಪಾದಿತಂ ಹರಿಣಾ ತು ಶಿಷ್ಟಪ್ರಸಿದ್ಧೇಃ ಇತಿ ವಿರೋಧ ಇತಿ ನ ಭ್ರಮಿತವ್ಯಂ. ಯತೋಹಿ ಆರ್ಯಶಬ್ದಸ್ಯಾಪಿ ಶಿಷ್ಟಪರತ್ವಾತ್. ಕೋ ನಾಮ ಶಿಷ್ಟ ಇತ್ಯುಕ್ತೆ ಮಹಾಭಾಷ್ಯೇ ಉಕ್ತಂ ಶಿಷ್ಟಲಕ್ಷಣಂ ಗ್ರಾಹ್ಯಂ. ಏವಂ ಆರ್ಯಮ್ಲೇಚ್ಛಾಧಿಕರಣ ಸಿದ್ಧಾಂತಂ ಪ್ರದರ್ಶ್ಯ ಸ ಏವಾಂಶಃ ಜೈಮಿನೀಯ ಸೂತ್ರಭಾಷ್ಯಾಬ್ದ್ಯುಲ್ಲೇಖನೇನ ದೃಢೀಕೃತಃ. ತಥಾ ಚ ಸೂತ್ರಂ ತೇಷ್ವದರ್ಶನಾತ್ ಸಮಾವಿಪ್ರತಿಪತ್ತಿರಿತಿ. ಅತ್ರ ಚ ಅಧಿಕರಣೆ ಯವಶಬ್ದಸ್ಯ ದೀರ್ಘಶೂಕೆ ಏವ ಶಕ್ತಿರಿತ್ಯತ್ರ ವಾಕ್ಯಶೇಷೋ ಹೇತುರ್ವಾ ಉತ ಆರ್ಯಪ್ರಸಿದ್ಧಿಃ ಕಾರಣಂ ವೇತಿ ಭಾಷ್ಯವಾರ್ತಿಕಕಾರಯೋಃ ಮಧ್ಯೆ ವಿದ್ಯಮಾನಃ ಮತಭೇದೋಪಿ ಪ್ರದರ್ಶಿತಃ. ಅಂತೆ ಅಸ್ಯ ಪಾಠಸ್ಯ ಅಂತೆ ಅಧಿಕರಣಸ್ಯ ವಾಸ್ತವಿಕಾರ್ಥ ಪ್ರದರ್ಶನೇನ ಅಧಿಕರಣ ವಿರೋಧೇ ಪರಿಹೃತೆ ಸತಿ ಅಪಭ್ರಂಶೆ ಶಕ್ತಿ ಸುದೃಢಾ ಜಾತ. ತತ್ರ ಪುನಃ ನ್ಯಾಯಭಾಷ್ಯಕಾರಾಣಾಂ ಸಂವಾದೋಪಿ ದರ್ಶಿತಃ.
वेदार्यम्लेच्छानां समेषां समानमाप्तलक्षणमिति कथनेन म्लेच्छानामपि यथार्थबोधकत्वं स्वीकृतम्। यदि अवभ्रंशेषु शक्तिर्न स्यात् तदा यथार्थबोधकत्वरूपम् आप्तत्वं कथं म्लेच्छानां प्रतिपादितं स्यात्। तस्मात् अपभ्रंशेषु शक्तिः सिद्ध्यति इति पाठस्यास्य सारः छात्रैः गृहीतश्च इति विश्वस्य अद्यतनं पाठं समापयामि। नमस्कारः।